मस्विनो व्याताम इखाना सर्वलोका इखाना पावकानाः सारस्वती पादेभिर्वाजिनी बाते जगियं वष्टो धिया भासो अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मारुतो देवता विश्वे देवा देवता वरुणो देवता हरि ओम। नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयमानिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। परमादरणीयाः सर्वे सहभागिनः संस्कृतानुरागिणश्च भवन्तः जानन्ति एव यद् लगमस्त आदर्श संस्कृत महाविद्यालयः प्रारम्भकालतः एव संस्कृतस्य संस्कृतेश्च प्रचाराय प्रसाराय बद्धपरिकरः वर्तते। आरम्भकालतः एव अस्य महाविद्यालयस्य संस्थापक महोदयाः ये खलु आसन् जगदीश नारायण ब्रह्मचारिणः, ते अस्य महाविद्यालयस्य स्थापनाम् एव कृतवन्तः। एतद् यत् संस्कृतस्य संस्कृतेश्च प्रचारः प्रसारः भवेत्, तदर्थमेव अस्य महाविद्यालयस्य स्थापना जाता। तदनुसारं प्रारम्भकालतः एव एषः महाविद्यालयः समग्रे भारते अपि तु विश्वस्मिन् इति वक्तुं शक्यते यत् एतादृशः महाविद्यालयः अन्य कोऽपि नास्ति। यादृशः कार्यः संस्कृतस्य प्रचाराय प्रसाराय एषः महाविद्यालयः कृतवान् करोति वा तादृशः अन्य कोऽपि महाविद्यालयः न करोति इति कथनं तु अतिशयोक्तिः न भविष्यति। तत्परम्परायाम् एव अस्माकं महाविद्यालये प्रति शनिवासरं विशिष्ट व्याख्यानं भवति, विशिष्ट विदुषां विशिष्ट व्याख्यानं भवति। तत्र कदाचित् प्रातिभ व्याख्यान वल्लरी माध्यमेन कार्यक्रमः भवति, कदाचित् च महतां विदुषां विशिष्ट व्याख्यानात्मकः शास्त्रावगाहिनी कार्यक्रमः भवति। तत् परम्परायाम् अस्मिन् शनिवासरे कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य पूर्वकुलपतयः विविध विद्या विद्योतितान्तःकरणाः न केवलं साहित्य शास्त्र मर्मज्ञाः अपि तु तदंगतया सर्वेषां शास्त्राणां रहस्यज्ञाः अस्माकं गुरुवर्गा मातृभाषावद् संस्कृत भाषा भाषिणः डॉक्टर देवनारायण झा महाशयाः अस्माकं गुरुवर्गाः अद्य एतेषां महानुभावानां विशिष्ट व्याख्यानं भविष्यति इति पूर्व सूचना वर्तते एव भवतां कृते। तदर्थं कस्याचित् अपि सभायाः सम्यक् सञ्चालनार्थम् एकस्य अध्यक्षस्य आवश्यकता भवति। तदनुसारम् अस्याः अद्यतनीया या सभा वर्तते अस्याः सभायाः अध्यक्षतां करिष्यन्ति कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य वर्तमान कुलपतयः जन आदर्श संस्कृत महाविद्यालयस्य प्रबंध समितेः वर्तमान अध्यक्षाः तस्यैव महाविद्यालयस्य लगम आदर्श महाविद्यालयस्य पूर्व प्राचार्याः
अधुना KSDSU संस्कृतविश्वविद्यालयस्य कुलपतिः वर्तन्ते डॉक्टर शशिनाथ झा महाशयः। स एव अस्याः सभायाः नमो नमः गुरुदेव। ध्वनि न आगच्छति महोदयः, ध्वनि न आगच्छति। आगच्छति, ध्वनिः आगच्छति, भवान् स्वस्य पश्यतु। समस्या तु भवतः पार्श्वे वर्तते, समाधानं करोतु। अस्याः सभायाः अध्यक्षतां करिष्यन्ति शशिनाथ झा महाशयः। कथयति कि निर्विघ्न समाप्ति कामो मंगलम आचरेत् इति वर्तते अस्माकं परंपरा। तस्यां परंपरायां वैदिक मंगलाचरणं श्रुतम् अस्माभिः। एतदनन्तरं जाह्नवी पत्रिकायाः संपादिका वर्तते डॉक्टर मीनाक्षी महोदयाः। ते डॉक्टर मीनाक्षी महोदयाः निवेद्यन्ते यत् अत्र उपस्थिता भूत्वा समारंभं कुर्युः, कार्यक्रमस्य समारंभं कुर्युः डॉक्टर मीनाक्षी महाशयाः। आगच्छन्तु। धन्यवाद महोदय। वाणी श्रूयते इदानीं। नयनानन्द सन्दोह तुन्दिलीकरणक्षमा तिरयत्याशु सन्तापं कापि कादम्बिनी मम स्मृतापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्वषां वलयिता शतैर्विद्युतां कलिन्दनगनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। समुपस्थित सभासद, अध्यक्ष महोदय, विशिष्ट विद्वान, सभी के सम्मुख नतमस्तक होकर अपनी वाणी से, जो अल्पमति संयुक्त है, कुछ कहने का प्रयास कर रही हूँ। बाल भाषित समझकर उसे ज़रूर स्वीकार कीजिएगा। आदरणीय प्राचार्य महोदय ने दायित्व दिया है कि समारंभ किया जाए, परंतु उसके लिए मति, आयु, हर चीज़ में बहुत छोटी हूँ। तो जिस तरह बालकों की वाणी का आनंद बड़े हमेशा लेते हैं, उसी परंपरा का निर्वहन करते हुए कहीं दोष हो तो उसके लिए मुझे क्षमा कीजिएगा। आज के जो विशिष्ट वक्ता हैं, आदरणीय देव नारायण जी झा, जिन्हें कई पुरस्कार मिले हैं, सर्वोच्च राष्ट्रपति पुरस्कार से जो सम्मानित हैं, वे साहित्य शास्त्र के साथ साथ न्याय के भी प्रकांड विद्वान हैं। क्यों? क्योंकि न्याय से ही वह पुनः अपने पद पर अभिषिक्त हुए हैं। न्याय, सर्वोच्च न्याय सत्ता भी उन्हें स्वीकार करती है। और कहा भी जाता है साहित्य शास्त्र वहाँ सुदृढ़ हो जाता है जहाँ न्याय की भाषा में उसकी स्थापना की जाए। उसी सुदृढ़ता से वह यहाँ साहित्य आकाश में देदीप्यमान है। हम उनका हार्दिक अभिनंदन करते हैं, पत्रिका पक्ष और महाविद्यालय पक्ष दोनों की ओर से। ध्वनि आज का जो प्रकृत विषय है, ध्वनि या जिसे कहा जाए व्यंजना, उसको स्थापित करने की आवश्यकता ध्वनिकार स्वयं ही खारिज कर देते हैं एक सिरे से, क्योंकि वो सीधे कहते हैं कि प्रतीयमानं पुनरन्य देवं वस्वस्ति वाणीषु महाकवीनां यत्तत् प्रतिभा वयवातिरिक्तं विभाति लावण्यमिवांगनासु। आपको दिखाई नहीं दे रहा है इसलिए ध्वनि या व्यंजना शक्ति है नहीं, ये बात नहीं है। आप शास्त्र का अवगाहन कीजिए। व्यंजना आदि कवियों की वाणियों में, महाकवियों की वाणी में पहले से सिद्ध है। बाद में हम साहित्य शास्त्रीय व्यंजना को अतिरिक्त तत्व निकालकर, काव्य के सौंदर्य का अतिशयाधान न करने के कारण यदि निकाल कर रखते हैं तो ये कोई बड़ी बात नहीं है। उसी प्रकार यदि कहा जाए तो ध्वनि या व्यंजना एक अंतर्वर्ती धारा है। यथा दर्शन शास्त्र में योग अंतर्वर्तीनी धारा है, जिसका कोई भी दर्शन की सरणी जो है
वो उच्छेद नहीं कर सकती, वो हर सिरे से उसे स्वीकार करती है। वैसे साहित्य शास्त्र में व्यंजना वह शक्ति है जो न तो अभिधावादी या लक्षणावादी उसे उसका उच्छेद कर सकते हैं, क्योंकि वह अंतर्वर्ती धारा के रूप में शब्द की समस्त शक्तियों के भीतर से होकर प्रविष्ट होती है। तो किसी भी शक्ति के बाद होने के बाद उपस्थित नहीं होती, वह उन शब्द शक्तियों के साथ अपना प्रवाह, अपना सातत्य विद्यमान रखती है। चाहे उहणे चरणे पंदा भिसणे पत्तम ही रे हई बला का निर्मल मगरत भाण परिठिया शंख सुक्तिव, यह प्राकृत गाथा जो है वहां पर अभिधा के साथ साथ व्यंजना को हम लें तो वह स्थिर रूप में दिखाई देती है। ब्रह्म धार्मिक विश्रद्धा, अभिधा भले ही वहां नकार दे, व्यंजना समक्ष अर्थ उपस्थापित करती है। तो यहाँ पर समस्त शब्द शक्तियों के साथ जो वैशिष्ट को लिए हुए होती है वही व्यंजना होती है, वही सार होता है। काव्य प्रकाशकार ने तो उन्हें तीनों ही वाच्यार्थों के साथ अन्वित ही माना है। व्यंजना को स्वीकार करते समय ही उन्होंने कहा है कि व्यंजना वह शक्ति होती है जो साहित्य को सहृदय के हृदय को आप्लावित करने का सामर्थ्य रखती है। बाकी काव्य तो आसानी से गढ़े जा सकते हैं, पर महाकवि बिना व्यंजना के गमन नहीं कर सकते। हमारे समस्त छात्रों को यही समस्या होती है कि व्यंजना समझने के लिए बहुत कुशाग्र बुद्धि होना आवश्यक होती है, वही पहली शर्त होती है। चाहे काव्य प्रकाश पढ़ लें, चाहे रस गंगाधर पढ़ लें, चाहे ध्वन्यालोक पढ़ लें, व्यंजना तक प्रवेश करने के लिए किसी सशक्त हाथ की आवश्यकता होती है जो खींच कर हमें वहां तक लेकर जाए। तो आज वो हमें हस्त प्राप्त हो चुका है। अधिक न बोलते हुए मैं उन्हीं से निवेदन करना चाहूंगी कि वह हमें सम्यकतया व्यंजना के स्वरूप को बताए, ताकि छात्रों के साथ साथ हमारा भी उपकार हो सके। नमस्कार, धन्यवाद। काव्यशास्त्र विनोदेन कालो गच्छति धीमतां व्यसनेन च मूर्खानां निद्रया कलहेन वा इति न्यायेन अस्माकं महाविद्यालये यदारभ्य डॉक्टर सदानंद झा महाशयः प्राचार्यं पदम् अलङ्कृतवन्तः तदारभ्य महाविद्यालये तो काव्यशास्त्र विनोदाय, छात्राणां हिताय, संस्कृतस्य विकासाय, प्रचाराय, प्रसाराय च एतादृशः कार्यक्रमः भवति एव। तत्र आरम्भकालतः एव मीनाक्षी जोशी महाशया या वर्तते सा अस्माकं महाविद्यालयस्य कार्यक्रमे अस्याः सहभागिता भवति इति धन्यवादार्हः वर्तते। श्रुतम् अस्माभिः इदानीं ध्वन्यालोकस्य एकां कारिकां श्रुतवन्तः वयं। प्रतीयमानं पुण्यं यदेव वस्वस्तु मानिषु महाकवीनां यत्तत् प्रसिद्धावयवाति रिक्तं विभाति लावण्य विवाङ्गनासु इति वर्तते। प्रतीयमानस्य व्यङ्ग्यार्थस्य किं कथयति बोधिका कारिका ध्वन्यालोकस्था भवतु। साहित्यशास्त्रं तु व्यङ्ग्यार्थे एव स्थितं वर्तते इति वक्तुं शक्यते। यतोहि साहित्यशास्त्रस्य आत्मा वर्तते व्यङ्ग्यार्थः। तत्र कथयति अभिधा लक्षण तिस्रः शब्दस्य सप्तयः अर्थोऽपि त्रिविधः शब्दोऽपि त्रिविधः इति वर्तते। भवतु नाम अत्र तु अस्माकं गुरवः एव अद्य विशिष्ट व्याख्यातारः वर्तन्ते। तत्र तु अस्माकं किमपि कथनं तु किं कथयति बलवदेव भविष्यति। भवतु नाम अद्य महतः प्रमोदस्य विषयः वर्तते यत् बहवो विद्वांसः अत्र सम्मिलिताः वर्तन्ते। यथा वयं पश्यामः तत्र विशिष्टानां विदुषां समक्षे महाविशिष्टानां विदुषाम् अस्माकं गुरुवर्गानां साहित्यशास्त्रमर्मज्ञानां तत्र भवतां परमादरणीयानां डॉक्टर देवनारायण झा महाशयानां व्यंजना विषये साहित्यस्य आत्मा या वर्तते व्यङ्ग्यः व्यङ्ग्यार्थः व्यञ्जना वा या वर्तते तत्र तद्विषये वर्तते व्याख्यानम् इति महता प्रमोदस्य विषयः। अतः परम किम कथयति आते न आदर दिया जाते दिया न हस, इतने में दोनों गए पाहुन और गिरहस इति वर्तते लोकोक्ति। तत्र तद अनुसारं
समागतानाम् अतिथीनां सहभागिनां विदुषां संस्कृतानुरागिणां स्वागतार्थम् अस्माकं महाविद्यालयस्य सहायकाचार्याः डॉक्टर रमेश झा महाशयाः संस्कृत भारत्याः मन्त्रिणः प्रार्थ्यन्ते ते आगच्छन्तु आगतानां समस्तातिथीनां विशिष्टविदुषां संस्कृतानुरागिणां स्वागतं कुर्वन्तु। डॉक्टर रमेश झा महाशय। ध्वनि आगच्छति वा राघव जी? ध्वनि आयाति? आम् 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 आगच्छति महोदय। सुख संतान सिद्ध्यर्थम नत्वा ब्रह्माच्युतार्चितं गौरी विनायकोपेतं शंकरं लोक शंकर। हर्षस्य विषयोऽयं यद् अद्य अस्माकं शास्त्र मिथिलायाः शास्त्र परंपरायाः विद्वांसः अत्र उपस्थिताः सन्ति। अद्य अस्माकं महाविद्यालयस्य शास्त्रावगाहनी व्याख्यानमाला कार्यक्रमे एतेषां स्वागतं कर्तुं मम हृदयम् आनन्दितम् अस्ति, आनन्दम् अनुभवामि अहम्। अत्र अस्माकं कार्यक्रमस्य अध्यक्षत्वेन विराजन्ते प्रोफेसर शशिनाथ झा महाभागाः। एते अस्माकं पूर्वप्राचार्याः अपि आसन् महाविद्यालयस्य इति तु परिचये उक्तमेव। तथा च एते अस्माकं प्रबंध समिति अध्यक्षत्वेन अपि एते सन्ति, विराजन्ते वर्तमानकाले। तथा च संस्कृत विश्वविद्यालयः दरभंगा मध्ये कामेश्वर सिंह संस्कृत विश्वविद्यालयः तस्य कुलपतित्वेन सन्ति। एतेषां स्वागतं स्वागतं कुर्मः वयं। यतोहि पुनश्च अत्र विशिष्ट व्याख्यानकर्तृरूपेण अस्माकं कार्यक्रमे उपस्थिताः सन्ति मम गुरवः। एतेषां सान्निध्यं किञ्चित् प्राप्तम् अस्ति। एतेषाम् आशीर्वादेनैव अद्य वयम् अत्र उपस्थिताः नाम यत्किमपि ज्ञानम् अस्ति तत्र एतेषां महत् योगदानम्। एतेषामपि स्वागतं कर्तुं मम अत्र सहभागिता अस्ति, परन्तु अहं तु एकं श्लोकं रघुवंशस्य स्मरामि। क्व सूर्य प्रभवो वंशः क्व चाल्त विषया मतिः तितिर्षुर्दुस्तरात् मोहात् उदुपे नास्ति सागरम् इति। तस्य भावार्थेन यतोहि गुरूणां स्वागतं कर्तुम् इति अवसरः लब्धः इति मम तु सौभाग्यम्। एतेषाम् आशीर्वादेनैव अत्र अस्मि। एते शास्त्रपरम्परायाः विद्वांसः सन्ति, तथा च उत्तमवक्तारः सन्ति। एतेषां वक्तृत्वक्षमताम् इदानीं वयं पश्यामः। पुनः परिचये तु उक्तमेव किं किं शास्त्रम् एतेषां सन्निकटे सन्ति, नाम एते किं किं शास्त्रं धारयन्ति इति अपि परिचयः। एतेषामपि इदानीम् अहं पुष्पगुच्छैः तथा चरणकमलयोः मम प्रणामान् संयोज्य इदानीम् एतेषां स्वागतं करोमि इति। तथा च अस्माकं प्राचार्याः इदानीं सन्ति प्रोफेसर सदानंद झा महाभागाः। एते अस्माकम् उत्साहं सर्वदा वर्धयन्ति। एते अपि विद्वांसः सन्ति। भारते एतेषामपि एकं स्थानम् अस्ति। एते अपि पंडित परंपरायाः विद्वांसः सन्ति। एतेषामपि स्वागतं करोमि। तथा च प्रत्यक्ष परोक्षरूपेण अत्र ये केचन विद्वांसः सन्ति सर्वेषामपि अहम् अत्र कार्यक्रमे अस्मिन् स्वागतं करोमि इति एव उक्त्वा अहं स्वस्य वचनं विरमामि इति भवतु नाम। सर्वेभ्यः प्रणामाः। श्रुतम् अस्माभिः अस्मदीय महाविद्यालयीय डॉक्टर रमेश झा महाशयानां समागतानाम् अतिथीनां स्वागत भाषणं। मान्यः अस्माकं महाविद्यालयः यः वर्तते सः इदानीमपि अत्र बहवः छात्राः वर्तन्ते, ये खलु सार्धचतुर्वादनतः प्रातः सार्धचतुर्वादने उत्थाय प्रातः कृत्यतः सायंकालपर्यन्तं
रात्रौ 9 पर्यन्तं या भवति दिनचर्या तस्याः दिनचर्यायाः सम्यक् पालनं कुर्वन्ति अत्रत्याः छात्राः। प्रातः 4:30 एव आरभ्य तदारभ्य रात्रौ 9 पर्यन्तं या दिनचर्या वर्तते शास्त्रीया दिनचर्या तस्याः दिनचर्यायाः पालनं सर्वे छात्राः कुर्वन्ति, अत्रत्याः अध्यापकाः कारयन्ति। एतादृशः महाविद्यालयः अहं मन्ये यत् अन्यत्र भारते वा कुत्रापि न भवेत् इति अहं मन्ये। तादृशे महाविद्यालये एतादृशः कार्यक्रमः भवेत् इति महता गौरवाय, छात्राणां लाभाय, तेषाम् उत्साहवर्धनाय इति अहं चिन्तयामि। अद्यतनीय विशिष्ट वक्तारः ये वर्तन्ते तेषां विषये अहं किं वदामि। अहं तु तेषां महानुभावानां छात्रः अस्मि, अन्तेवासी। तादृशः छात्रः यः खलु चतु इत्यार्थ भवति, शास्त्रे चतु इति कथनस्य आशयः वर्तते यत् आदितः अन्तपर्यन्तं काव्यप्रकाशस्य, धन्यालोकस्य, रसगंगाधरस्य ये खलु साहित्यशास्त्रे प्रौढग्रन्थाः वर्तन्ते तेषां ग्रन्थानाम् अध्ययनम् एतेभ्यः महानुभावेभ्यः अहं कृतवान् अस्मि इति जानन्तु भवन्तः। अतः एतेषां महानुभावानां परिचयम् अहं किं कथयिष्यामि। केन जानन्ति यत् अस्मिन् भारते, समस्ते भारते अस्मिन् समये एतादृशः विद्वांसः न सन्ति इति कथनम् अतिशयोक्तिः न भविष्यति। यतोहि भवतु नाम कला या वर्तते, क्षमता या वर्तते, सा भिन्ना भिन्ना भवति। केषुचित् विद्वत्सु लेखन कला भवति पूर्णतया, केषुचित् विद्वत्सु भाषण कला भवति पूर्णतया, केषुचित् विद्वत्सु किं कथयति स्मरण शक्ति भवति पूर्णतया, केषुचित् प्रशासन दक्षता भवति। परञ्च अस्माकं गुरुवर्गेषु डॉक्टर देवनारायण झा महाशयेषु ते ताः सर्वाः विद्यन्ते। अत्र भाषण क्षमता, शासन क्षमता, प्रशासन क्षमता, लेखन क्षमता सर्वाः शक्तयः विराजन्ते इति कथनम् अतिशयोक्तिः न भविष्यति। अस्तु, एतेषां महानुभावानां व्यक्तित्वविषये व्याख्यानं पृष्ठपेषणमेव भविष्यति। यतोहि एतेषां महानुभावानां परिचयं केन जानन्ति समस्तेऽपि भारते वर्षे। तादृशानां विशिष्ट विदुषां व्याख्यानम् अद्य अस्माकं महाविद्यालयस्य कार्यक्रमे वर्तते इति महतः प्रमोदस्य विषयः वर्तते। पश्यन्तु, बहवः श्रोतारः सहभागिनः अपि वर्तन्ते अद्य एतेषां महानुभावानां विशिष्ट व्याख्यान श्रवणाय। अतः परं ते स एव महानुभावाः अस्माकं गुरुवर्गाः परम श्रद्धेयाः डॉक्टर देवनारायण झा महाशयाः निवेद्यन्ते यत् ते व्यञ्जन विषये अस्माकं मतौ बुद्धौ वा या शंका वर्तते, या किं कथयति अज्ञानता वर्तते, तस्याः निवारणं कुर्वन्तु। एतदर्थं महाशयाः गुरुवर्गाः निवेद्यन्ते, आगच्छन्तु। स्मृता करुणा तपं करुणया हरन्ति नृणाम् अभंगुरतनुतुषां बलयिता सतैर्विद्युतां कलिन्दगिरिनन्दिनी तटस्सुरद्रुमालम्बिनी मदीयमति चुम्बिनी भवतु कादम्बिनी। नमोऽस्तु सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमामि। सम्मान्याः शास्त्राम्भोधि निमज्जन निर्मलीकृतान्त अंतःकरणाः कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य कुलपतयः
अध्यक्ष महोदयाः, अद्यत्य सभायां समवेताः महाविद्यालयस्य प्राचार्याः डॉक्टर सदानंद झा महाशयाः, संयोजकाः, स्वागताध्यक्षाः, कार्यक्रमस्य संचालकाः राघव कुमार झा महाशयाः, अन्ये च विद्वांसः येषां नाम इदानीं न स्मर्यते, रमेश झाजी महाशयाः, मीनाक्षी महाशयाः, अन्येपि ये केचन संचालकाः अत्र समवेताः सन्ति, समुपस्थिताः सन्ति, ते सर्वे सर्वाः मतपक्षतः सभाजनीयाः, अभिनन्दनीयाः सन्ति। महतः प्रमोदस्य अयम् अवसरो यत् एवं भूतः कार्यक्रमः अनेन महाविद्यालयेन समायोजितः, यत्र शास्त्र चर्चा विषय चर्चा प्रवर्तते। तत्र साहित्य शास्त्रस्य प्रसिद्धाः वृत्तयः सन्ति, व्यञ्जनाः, आलङ्कारिकाः व्यञ्जनां स्वीकुर्वन्ति। तामेव व्यञ्जनां स्वकीय बुद्ध्या समुपस्थापयामि, यतो हि भवद्भिः एषः अवसरः मह्यं दत्तः, एतदर्थं भवन्तः धन्यवादार्हाः सन्ति। व्यञ्जना वृत्तिर्वर्तते, अलङ्कार शास्त्रेषु अभिधा वर्तते, लक्षणा वर्तते, तात्पर्याख्या वर्तते, व्यञ्जना वृत्ति वर्तते। व्यञ्जना वृत्तेः आवश्यकता कथं संजाता तर्हि दर्शन शास्त्रस्य काचन पृष्ठभूमिम् इदानीं स्मर्यते। तत्प्रकार तद्विशेष्य शाब्द बुद्धित्वावच्छिन्नं प्रति वृत्ति ज्ञानाधीन तत्प्रकारक विशेष्य को उपस्थिति कारणं भवति। कार्य कारण भावे वृत्ति शब्दस्य समावेशात् स्वयमेव विदुषां हृदि जिज्ञासा समुदेति यत् का नाम वृत्तिः। वृत्तिः किमुच्यते? वर्तनं वृत्तिर्व्यवहारः इति तु अन्या कथा, परन्तु अलङ्कार शास्त्रे या वृत्तिः वर्तते तस्या वृत्तेः उद्भवः कुत्र संजातः, कुत्र गमनीयं वर्तते, वृत्ति पदार्थः कः वर्तते, वृत्ति पदार्थस्य आवश्यकता कथं संजाता, तर्हि नैयायिकानां या पृष्ठभूमिः वर्तते सा पृष्ठभूमिः अस्माभिः अवलोकनीया। यतो हि शाब्दबोधस्य यः क्रमः वर्तते तत्र वृत्त्या तत्पदार्थयोः उपस्थितिः आवश्यकी भवति। तर्हि सा वृत्तिः का वर्तते? तर्हि उच्यते शाब्दबोधानुकूलार्थोपस्थित्यनुकूलः तत्पदार्थयोः सम्बन्धः वृत्तिः। तथा च वृत्तिपदार्थः अस्माभिः अवगतः यत् शाब्दबोधानुकूलार्थोपस्थित्यनुकूलः पदपदार्थयोः यः सम्बन्धः वर्तते सैव सम्बन्धः वृत्तिपदेन उच्यते। सा च वृत्तिः का? तर्हि आलङ्कारिकाणां गेहे चतस्रः वृत्तयः प्रथिताः सन्ति। अभिधा वृत्ति, लक्षणा वृत्ति, तात्पर्याख्या वृत्ति, व्यञ्जना वृत्ति। अभिधा वृत्ति, अभिधा शक्ति वृत्ति शब्दः शक्ति शब्देनापि उच्यते। अभिधा शक्ति, लक्षणा शक्ति, तात्पर्याख्या शक्ति, व्यञ्जना शक्ति। शक्ति शब्दः वृत्त्यपर पर्यायः वर्तते। वृत्ति शब्देनापि वक्तुं शक्यते, शक्ति शब्देनापि वक्तुं शक्यते, यतो हि शक्ति वृत्तयोः कश्चन भेदः नास्ति। तथा च साक्षात् संकेतितार्थस्य बोधिका शक्तिर्या भवति सा अभिधा शक्ति उच्यते। दस्मिन् अर्थे यस्य शब्दस्य अव्यवधानेन शक्तिः गृह्यते सा शक्ति अभिधा इत्युच्यते। अतएव सा अभिधा शक्ति नैयायिकानां गेहे ईश्वरेच्छापि उच्यते। ईश्वरेच्छैव शक्ति इति नैयायिकानां सरणी। सैव शक्ति आलंकारिकाणां मते अभिधा इत्युच्यते। साक्षात् संकेतितार्थस्य बोधनात् अग्रिमा अभिधा। साक्षात् न तु परंपरया,
साक्षात संकेतितम अर्थम जो विधत्ते सवाचक अलंकार शास्त्रे शब्दों त्रिविधा वाचक लक्षक व्यंजक अपरः तात्पर्यार्थ बोधक वाक्यम भवति परंतु तीसरा शक्तयः वर्तन्ते शब्दों त्रयः वर्तन्ते वाचकः लक्षकः व्यंजकः इति शब्दस्य त्रयो भेदाः सन्ति अर्थस्यापि त्रयो भेदाः सन्ति वाचकेन यस्य अर्थस्य बोधो जायते वाच्यार्थ बोधिका जा शक्ति भवति सा अभिधा भवति लक्ष्यार्थ बोधिका जा शक्ति भवति सा लक्षणा भवति व्यंग्यार्थ बोधिका जा शक्ति भवति सा व्यंजना भवति अतएव उक्तम दर्पण कृता वाच्यो अर्थो अभिधया बोध्यो लक्ष्यो लक्षणया मतः व्यंग्यो व्यंजनया तासु तीसरा शब्दस्य तीसरा शक्तयः सन्ति तत्र वाच्यार्थ बोधिका अभिधा लक्ष्यार्थ बोधिका लक्षणा लक्षणा शक्ति वस्तुतः स्वाभाविकी नास्ति लक्षणा शक्ति कृत्रिमा वर्तते कल्पिता वर्तते जागतिक व्यवहार निर्वाहाय काव्यशास्त्रस्य व्यवहार निर्वाहाय समय शास्त्राणां मध्ये यह कश्चन व्यवहारो वर्तते तस्य व्यवहारस्य संपादनाय लक्षणावृत्ति अस्माभिः अंगीक्रियते यतो हि लक्षणा शक्ति स्वाभाविकी नास्ति ईश्वरोद्भाविता न वर्तते एतावता कल्पिता वर्तते लक्षणा शक्ति यथा हि अभिधा शक्ति शब्दे तिष्ठति तथैव लक्षणा शक्ति अर्थे तिष्ठति लक्षणा शक्ति शब्दस्य वृत्ति नास्ति लक्षणा शक्ति अर्थस्य वृत्तिर्वर्तते अतएव उक्तम मुख्यार्थवादे तद्युक्तो जयान्नोर्थ प्रतीयते रूढ़े प्रयोजनाद्वासौ लक्षणा शक्तिरर्पिता तथा च तस्यापि लक्षणायाद्वौ भेदौ विद्येते लक्षणा अजत लक्षणा रूढ़ी लक्षणा रुदनवती लक्षणा अन्ये च बहवः भेदाः सन्ति परन्तु व्यञ्जनाया यत्र आवश्यकता भवति सा लक्षणा प्रयोजन मूला लक्षणा फल लक्षणा उच्यते प्रयोजन मूला लक्षणा भवति लक्षणा शक्ति अर्थे वर्तते एका शक्ति वर्तते तात्पर्याख्या शक्ति तात्पर्याख्यां वृत्तिमाहु पदार्थान्वय बोधने तात्पर्यार्थम तदर्थम च वाक्यम तद्बोधके परे सा शक्ति वाक्यार्थ बोधिका वर्तते यतो हि अन्युताभिधानवादी नाम मतम वर्तते अभिहितान्वयवादी नाम मतम वर्तते अन्युताभिधानवादी नाम मते अनादिकालतः शब्दाः अन्युता एव सन्ति तदर्थं कस्याश्चित् वृत्तेः आवश्यकता न भवति अन्युतानामेव अभिधानं भवति एतदर्थं तत्र कस्यापि वृत्त्यन्तरस्य तेः लक्षणाया वा आवश्यकता न भवति यतो हि अन्युतानामेव तत्र अभिधानं भवति अभिहितान्वयवादीनां मते यदा अभिधया पदार्थाः अभिधीयन्ते अभिधीयमानानां पदार्थानां साकल्येन बोधः कथं स्यात् वाक्यार्थ रूपेण बोधः कथं स्यात् तदर्थं काचन वृत्ति अनुष्ठेया सा च वृत्ति का अभिधान भवितुमर्हति यतो हि वाच्यार्थ बोधिका अभिधा शक्ति वाच्यार्थं बोधयित्वा विरता संजाता लक्षणया लक्ष्यार्थस्यैव बोधो जायते तर्हि वाक्यार्थस्य बोधाय काचन वृत्ति अपेक्षिता भवति तदर्थं नव्यनैयायिकैः अन्यैश्च मीमांसकैः एका तात्पर्याख्या वृत्ति स्वीकृता यया वृत्त्या घटं करोति रामः गृहं गच्छति अस्य वाक्यार्थस्य बोधो जायते एतदर्थं भवति तात्पर्याख्या वृत्तेः आवश्यकता एतत् सर्वं मनसि निधाय दर्पण कृता उक्तं तात्पर्याख्यां वृत्तिमाहु पदार्थान्वय बोधने तात्पर्यार्थं तदर्थं च वाक्यं तद्बोधकम् अतः मम्मटाचार्येणापि तात्पर्यार्थोपि केषुचित् उक्त्वा तात्पर्यार्थोपि केषुचित् इत्यस्य अर्थः केषाञ्चित् इति केषाञ्चिन् विद्वांसां मते तात्पर्यार्थोपि कश्चन पदार्थः वर्तते तात्पर्याख्या नामिका काचन वृत्ति वर्तते इति मम्मटेनापि स्वकीय काव्य प्रकाशे उदाहरणं दत्वा सूत्रं दत्वा अयं पक्षः मम्मटेनापि स्वीकृतः भवतु तर्हि वाच्यार्थ बोधिका शक्ति अभिधा संजाता लक्ष्यार्थ बोधिका शक्ति लक्षणा संजाता वाक्यार्थ बोधिका शक्ति तात्पर्याख्या संजाता
तर्हि व्यङ्ग्यार्थस्य बोधः कथं स्यात्? यः खलु द्वितीयार्थो भवति अनेकार्थस्य शब्दस्य संयोगाद्यै नियन्त्रिते एकत्रार्थे अन्यधीर हेतुर्व्यञ्जना सा विधाश्रया यत्र अनेकार्थका शब्दा भवन्ति यथा हरि प्रभृतयः अर्जुन प्रभृतयः बहवः शब्दाः सन्ति। तत्र एकस्मिन् काले यदि हरि शब्दः उच्चार्यते तर्हि समे अर्थः तत्र एकौघी भूता भवन्ति। तत्र हरि शब्दस्य को अर्थः अस्माभिः अत्र स्वीकरणीयः, सैन्धव शब्दस्य को अर्थः स्वीकरणीयः। एतदर्थम् अभिधा मूलाया व्यञ्जनाया आवश्यकता भवति। यतोहि बहवः शब्दाः अनेकार्थकाः सन्ति। तर्हि कस्य अस्य शब्दस्य कस्मिन् अर्थे तात्पर्यं वर्तते इत्येतदर्थं संयोगादयः तत्र आहूयन्ते। संयोगादयः आगत्य ते सर्वे ये निर्णायकाः सन्ति ते तत्र प्रतिपादयन्ति यदत्र अस्य शब्दस्य अस्य अनेकार्थकस्य शब्दस्य अस्मिन् अर्थे तात्पर्यं वर्तते। तर्हि तस्मिन् अर्थे नियन्त्रिते सति यदा अन्यः कश्चन अर्थः अवगम्यते द्वितीयार्थः प्रतीयते स अर्थः कया वृत्त्या बोध्येत एतदर्थं व्यञ्जनावृत्तेः आवश्यकता भवति। यतोहि नैयायिकानां सिद्धान्तः वर्तते अजौपद्याच ज्ञानानां मनसोऽणुत्वमिष्यते एकालावच्छेदेन ज्ञानद्वयस्य उत्पत्तिर्न भवितुमर्हति कुतः मनसोऽणुत्वात्। तर्हि मनसा अणुत्वात् एक कालावच्छेदेन अर्थद्वयस्य प्रतीतिर्न भवति एक कालावच्छेदेन एकस्य अर्थस्य प्रतीतिर्भवति। एकस्य अर्थस्य प्रतीतौ सत्यां द्वितीयार्थस्य उपस्थितिर्कया वृत्त्या स्यात् तदर्थम् आलङ्कारिकाः व्यञ्जनां स्वीकुर्वन्ति। तन्मते अभिधा मूला व्यञ्जना वर्तते जया वृत्त्या द्वितीयार्थस्य प्रतीतिर्भवति। भवतु नाम व्यञ्जना वृत्तिर्वर्तते व्यङ्ग्यार्थ बोधिका वर्तते। व्यङ्ग्यो यः खलु अर्थः भवति स कदाचित् स्वप्नेपि वाच्यो न भवति। यथैव वेदांत शास्त्रे ब्रह्मणः मायायाः अनिर्वचनीयता स्वीक्रियते। मिथ्याभूता माया यथा निर्वचनीया वर्तते वाग्विषयता तत्र नास्ति। तथैव रसादिलक्षणः अर्थः स्वप्नेपि न वाच्यः अभिधया बोध्यो न भवति वाच्यो न भवति इति अभिनवगुप्तपादाचार्येण ध्वन्यालोके प्रतिपादितम्। एतावता वाच्यो न भविष्यति तर्हि व्यङ्ग्यो भविष्यति। तर्हि व्यङ्ग्यो भविष्यति तर्हि कया वृत्त्या तस्य अर्थस्य प्रतीतिर्भवति। यतोहि अर्थबोधे कस्याश्चिदपि वृत्तेः आवश्यकता भवति। तर्हि आलङ्कारिकैः व्यञ्जनावृत्तिः स्वीकृता कल्पिता यत् व्यञ्जनां विना तुरीयार्थस्य बोधो न भवितुमर्हति अतः व्यञ्जना अस्माभिः स्वीकरणीया। तत्र बहवः विप्रतिपत्तयः सञ्जाताः ये अभिधावादिनः सन्ति तेषां मते अभिधेयैव व्यङ्ग्यार्थस्यापि बोधो भवति। ये खलु लक्षणवादिनः सन्ति तन्मते लक्षणायामेव व्यञ्जनायान्तर्भावो भवति। ये खलु तात्पर्यवृत्तिवादिनः सन्ति तेषां मते तात्पर्याख्यायां वृत्तावेव व्यङ्ग्यार्थस्य अन्तर्भावो भवति। परन्तु एते सर्वे पक्षाः कल्पिताः सन्ति। वास्तविकी चर्चा वर्तते यत् नैव व्यङ्ग्यार्थस्य अन्तर्भावः अभिधायां कर्तुं शक्यते न वा लक्षणायां कर्तुं शक्यते न वा व्यञ्जनायां न वा तात्पर्याख्यायां कर्तुं शक्यते। व्यङ्ग्यार्थः अभिनवः पदार्थः वर्तते। अभिनवः यः पदार्थः वर्तते तस्य पदार्थस्य कृते तस्य पदार्थस्य बोधाय काचन अभिनवा वृत्तिः स्वीकरणीया तुरीया वृत्तिः स्वीकरणीया सा च व्यञ्जनैव भवितुमर्हति नान्या काचन अपरा वृत्तिः। यतोहि जानन्तु भवन्तः महिमभट्ट सदृशा विद्वांसः सन्ति अनुमाने एव व्यञ्जनाम् अन्तर्भावयन्ति तन्मते व्यञ्जना नामिका काचन वृत्तिर्नास्ति। कुन्तकः वर्तते तन्मते वक्रोक्तिरेव चमत्कारभूता वर्तते। वक्रोक्तावेव व्यङ्ग्यार्थस्य अन्तर्भावः कर्तुं शक्यते नैव व्यञ्जना उपासनीया। ये खलु मीमांसकाः सन्ति तन्मतेपि व्यञ्जना नास्ति। ये खलु नैयायिकाः सन्ति
ते नैयायिका लक्षणा पर्यन्तम् अनुधावन्ति परन्तु व्यञ्जनां न स्वीकुर्वन्ति। परन्तु एते सर्वे शास्त्रकाराः पृच्छन्ते यत् या कापि वृत्ति भवति सा वृत्ति स्वार्थबोधिका एव भवति, स्वार्थे एव तस्याः वृत्तेः शक्ति भवति, न तु स्वार्थं विहाय अन्यस्मिन् अपि अर्थे कस्याश्चित् शक्तेः कस्याश्चित् वृत्तेः प्रवृत्तिर्दृश्यते। यथा उदाहरणतया ब्रवीमि, ममटाचार्येण सम्यक् उक्तं, ज्ञानस्य विषयो हि अन्यत् फलमन्यद् उदाहृतं, फलं तु प्रकटता संवित्तिर्वा। लोके नैयायिकानामपि गेहे शरणौ यथा घटं दृष्ट्वा घटं पश्यामि, घटदर्शनानन्तरं शमेषां हृदि उदेति इत्याकारकं ज्ञानं यद् अयं घटः इति। तर्हि अयं घटः इति ज्ञानं समेषां विदुषां हृदि उदेति, तच्च ज्ञानं विषयता संबंधेन घटे तिष्ठति, घटश्च विषयिता संबंधेन ज्ञाने तिष्ठति। तत्र भेदो वर्तते। ज्ञानस्य विषयः घटः वर्तते, घटे ज्ञानं विषयता संबंधेन वर्तते, तर्हि ज्ञानेपि घटः केनचित् संबंधेन तिष्ठति, ज्ञाने घटः विषयिता संबंधेन तिष्ठति। तर्हि तत्र अयं घटः इत्याकारकं ज्ञानं प्रथमम् उदेति, या खलु व्यवसायभूतः वर्तते। तदनन्तरं द्वितीयं ज्ञानं हृदि समुपजायते यत् घटम् अहं जानामि इत्याकारकं द्वितीयं ज्ञानम् अनुव्यवसायभूतं द्वितीयं ज्ञानम् अस्माकं हृदि जायते। घटम् अहं जानामि इत्याकारकं यदि ज्ञानं वर्तते, तस्य ज्ञानस्य विषयः अयं घटः इत्याकारकं ज्ञानं वर्तते। एकं फलं वर्तते, एकं ज्ञानं फली वर्तते। अयं घटः इत्याकारकं ज्ञानं फलं वर्तते, घटम् अहं जानामि इत्याकारकं ज्ञानं फली वर्तते। फल फलिनोर्भेदः सूत्रामेव समुपजायते, उभयोर्भेदः सूत्रामेव दृश्यते। तर्हि यथैव न्यायमते अनुव्यवसायात्मकं ज्ञानं पृथक् भवति, व्यवसायात्मकं ज्ञानं पृथक् भवति, तथैव आलंकारिकानां मते वाच्यार्थभूतं यत् ज्ञानं वर्तते तत् पृथक् वर्तते, व्यङ्ग्यार्थभूतं यत् ज्ञानं वर्तते तत् पृथक् वर्तते। उमावल्लभ इव इत्याकारकः या खलु व्यङ्ग्यः वर्तते, तस्य व्यङ्ग्यस्य प्रतीतिर् उमावल्लभ इव। अत्र उपमालङ्कारो यद् व्यङ्ग्यः वर्तते तस्य प्रतीतिर् व्यञ्जनां विनां कथं भवितुमर्हति। व्यञ्जना तदर्थम् उपासनीया। नैयायिकानां मतेपि व्यञ्जनाया आवश्यकता भविष्यति, यतो हि ते नैयायिका फल फलिनोर्भेदं स्वीकुर्वन्ति, न हि फलमेव फली भवति। यथा फल फलिनोर्भेदः तत्र स्वीकार्यः वर्तते, साधीयान् पक्षः वर्तते, तथैव आलंकारिकाणां मतेपि वाच्यार्थः पृथक् व्यङ्ग्यार्थः पृथक्, वाच्यार्थ व्यङ्ग्यार्थयोः भेदः वर्तते। एवमेव मीमांसकानां मतेपि व्यञ्जना स्वीकरणीया, यतो हि मीमांसकाः स्वीकुर्वन्ति यत् अयं घटः इत्याकारकं ज्ञानं सञ्जातम्, इदं ज्ञानं घटे तिष्ठति, तत्रैव घटो मया ज्ञातः इत्याकारकं द्वितीयं ज्ञानं सञ्जायते। द्वितीयं ज्ञानं यद् वर्तते तत् प्रकटता इति नाम्ना व्यवहृतं वर्तते। तद् ज्ञानं प्रकटता शब्देन उच्यते मीमांसकैः। प्रथमं ज्ञानं तु विषयता संबंधिन तन्मते भी वर्तते। तर्हि मीमांसकानां मते अयं घट इत्याकारकं ज्ञानं विषयता संबंधेन घटे वर्तते, अथ च द्वितीयं ज्ञानं घटो मया ज्ञातः इत्याकारकं ज्ञानं तत्रैव यत्र प्रकटता वर्तते तत्रैव इदमपि ज्ञानं तिष्ठति इति तस्य मीमांसकस्य अभिप्रायः। मम्मटाचार्येण अपि अस्मिन् विषये काव्यप्रकाशे सूत्ररूपेण किमपि उक्तं, व्याख्याकारैः अपि तादृशी व्याख्या नैव कृता, यतो हि मीमांसकानां द्वौ पक्षौ वर्तते। एकः पक्षः मुरारी मिश्रस्य वर्तते, एकः पक्षः कुमारीभट्टस्य वर्तते।
मुरारी मिश्रस्य यः खलु पक्षः वर्तते तस्मिन् पक्षे प्रकटता शब्दस्य अर्थः वर्तते अनुमिति। प्रकटता अनुमिति वर्तते, यतो हि अत्र भवद्भिः विचारणीयः पक्षः वर्तते। भवन्तः विचारयन्तु यत् यत्र घटे अयं घटः इत्याकारकं ज्ञानं वर्तते, तत्रैव घटो मया ज्ञातः इत्याकारकं ज्ञानमपि वर्तते। तर्हि उभयोर्ज्ञानयोः विषयता क्व गता? घटे गता। घटे अयं घटः इत्याकारकं ज्ञानमपि तिष्ठति, तस्मिन्नेव घटे ज्ञातो मया घटः इत्याकारकं ज्ञानमपि तिष्ठति। उभयोर्ज्ञानयोः आश्रयस्तु एकः एव, यतो हि यदा एकत्रैव उभयोर्ज्ञानयोः सद्भावः वर्तते तर्हि फलफलिनोर्भेदः कथं भविष्यति? यथा न्यायमते एकं ज्ञानं व्यवसायात्मकं वर्तते, अपरं ज्ञानम् अनुव्यवसायात्मकं वर्तते। व्यवसायात्मकस्य ज्ञानस्य विषयता घटे वर्तते, अनुव्यवसायात्मकस्य ज्ञानस्य विषयता आत्मनि तिष्ठति, ज्ञाने तिष्ठति। तत्र फलफलिनोर्भेदः स्पष्टः सूत्रं जायते। परन्तु मीमांसकानां या सरणी वर्तते, कुमारीभट्टस्य या सरणी वर्तते, तन्मतम् आश्रित्य इदम् अवगम्यते यत् एकत्रैव विषयता संबंधेन अयं घटः ज्ञानम् इति ज्ञानं तिष्ठति, तत्रैव ज्ञातो मया घटः इत्याकारकं ज्ञानमपि तिष्ठति इति महदसमञ्जसं संजातं ममटाचार्येण। तत्र तादृशी व्युत्पत्तिः न कृता, सामान्यतया उक्ता यत् फलं तु प्रकटता संवित्ति वा। संवित्तिरनुव्यवसाय न्यायमते तु समीचीनः पन्था वर्तते, परन्तु मीमांसक मते एतादृशः विचारः कथं भवेत्? तर्हि बहुधा आलोडनेन बहवः विद्वांसः मया पृष्टाः देहल्यां, काश्यां, दरभङ्गायां। केचन एव विद्वांसः सञ्जाताः ये अस्य प्रश्नस्य समाधानं कैश्चित् विद्वद्भिः कृतं। तत्र स्वर्गतानाम् इदानीं पूज्यपादानां कीर्त्यानन्द महाशयानां स्मरणं करोमि। तैः सह यदा वार्तालापः सञ्जातः तर्हि तैः प्रतिपादितं यत् मुरारी मिश्रा ये खलु सन्ति ते इत्थं स्वीकुर्वन्ति, इत्थं पक्षं प्रतिपादयन्ति। तन्मते प्रकटता अपरपर्याया अनुमिति वर्तते, प्रकटता नास्ति अनुमिति वर्तते। प्रकटता अपरपर्याया अनुमिति फलं वर्तते, प्रकटता फलं नास्ति, यत्तु तत्र लिखितं वर्तते। प्रकटता फलं नास्ति, प्रकटता अपरपर्याया अनुमिति फलं वर्तते। यतो हि अयं घटः इत्याकारकं ज्ञानं यदा मीमांसकानां हृदि संजायते तदनन्तरं घटम् अहम् अनुमिनोमि इत्याकारकं ज्ञानं मीमांसकानां हृदि द्वितीयं ज्ञानं भवति। यथा नैयायिकानां मते नैयायिकानां हृदि अयं घटः इत्याकारकं ज्ञानं जायते प्रथमं, तदनन्तरं घटम् अहं जानामि इति अनुव्यवसायात्मकं ज्ञानं जायते। तर्हि उभयोः उभयत्र फलफलिनोर्भेदः सञ्जातः। तथैव प्रकटता अपरपर्याया अनुमिति वर्तते। अयं पक्षः मुरारी मिश्रस्य वर्तते। तैः मुरारी मिश्रैः अयं पक्षः स्वीक्रियते यत् घटज्ञानानन्तरम् एकं ज्ञानम् आत्मनि जायते, तद् ज्ञानम् अनुमान शब्देन व्यपदिश्यते। घटम् अहम् अनुमिनोमि। तर्हि घटम् अहम् अनुमिनोमि इत्याकारकं ज्ञानम् आत्मनि संजाता अनुमिति। तर्हि अत्रापि फलफलिनोर्भेदः सञ्जातः। नैयायिकानां मतेपि फलफलिनोर्भेदः सञ्जातः। तत्र फलं सञ्जातम् अयं घटः इत्याकारकं ज्ञानं, फलि सञ्जातं तावत् घटम् अहं जानामि इत्याकारकम् अनुव्यवसायात्मकं। तथैव मीमांसक मतेपि अयं घटः इत्याकारकं ज्ञानं प्रथमम् उदेति, तदनन्तरं घटम् अहम् अनुमिनोमि इत्याकारकं ज्ञानम् आत्मनि सञ्जायते। अनया रीत्या उभयत्र शास्त्रे व्यञ्जनावृत्तेः आवश्यकता प्रतिपादिता भवति। मीमांसकानां गेहेपि व्यञ्जनाय आवश्यकता वर्तते, नैयायिकानां गेहेपि व्यञ्जनाय आवश्यकता वर्तते। यतो हि वाच्यार्थ ज्ञानं पृथक् भवति, व्यवसायात्मकं ज्ञानं पृथक् भवति, अनुव्यवसायात्मकं ज्ञानं पृथक् भवति। तथैव प्रकटता पृथक् भवति,
वाच्यार्थ ज्ञानं पृथक् भवति तथैव अस्माकं गेहेपि आलंकारिकाणां गेहेपि वाच्यार्थ ज्ञानं पृथक् भवति लक्ष्यार्थ ज्ञानं पृथक् भवति व्यंग्यार्थ ज्ञानं पृथक् भवति। अतः व्यंजना स्वीकरणीया। व्यंजनां विना तुरीयार्थस्य बोधो नैव भवति। व्यंजना वृत्ति विषये बह्व्यः चर्चाः सन्ति। यदुक्तं प्रतीयमानं पुनरन्ददेव वस्तुस्तु वाणीषु महाकवीनां जत्तत् प्रसिद्धा वैवातिरिक्तं विभाति लावण्यमिवाङ्गनासु। यथा हि अङ्गनासु लावण्यं पृथक् निर्वण्यमानं भवति, न हि अङ्गेन संस्पृष्टं प्रतीयमानं लावण्यं भवति। लावण्यं हि नाम अवैर संस्थानाभिव्यङ्ग्यम् अवयवान्तरम् एव। लावण्यम् अवैर संस्थानाभिव्यङ्ग्यम् अपि भवति, परन्तु अवयवान्तरं भवति। न तु यः खलु अवयवः वर्तते तदेव व्यङ्ग्यार्थः भवति, तदेव व्यङ्ग्यः वर्तते, स खलु नास्ति, स पक्षः नास्ति। यथैव लावण्यं शरीराद् अभिन्नोऽपि भिन्नं प्रतीयते तथैव व्यङ्ग्यार्थमपि वाच्यार्थात् अभिन्नोऽपि भिन्नः प्रतीयते। यतो हि कुत्रचित् अभिधामूला व्यञ्जनया यदा व्यङ्ग्यार्थस्य प्रतीतिर्भवति तत्र अभिधेयानुसूतः वाच्यार्थानुसूतः एव व्यङ्ग्यार्थस्य प्रतीतिर्भवति। लक्षणामूला व्यञ्जनाया प्रतीतिर्भवति तत्र लक्षणया अनुसूतः एव व्यङ्ग्यार्थस्य प्रतीतिर्भवति। सर्वत्र उपकारकतया लक्ष्यार्थोऽपि तिष्ठति, लक्ष्यार्थोऽपि तिष्ठति। यतो हि एकस्य व्यञ्जकत्वे तदन्यस्य सहकारिता। यत्र शब्दस्य व्यञ्जकत्वं वर्तते तत्र अर्थस्य सहभागिता वर्तते, यत्र अर्थस्य अर्थीमूलायां व्यञ्जकता वर्तते तत्र शब्दस्य सहभागिता भवति। यतो हि अभिधामूला व्यञ्जनायां शब्दस्य प्राधान्यं वर्तते, अर्थी व्यञ्जनायां अर्थस्य प्राधान्यं वर्तते। क्यों? यतो हि तत्सत्त्वे तत्सत्त्वम् अन्वयः, तदभावे तदभावः व्यतिरेकः। यस्य सत्त्वे यस्य अर्थस्य प्रतीतिर्भवति तत् सो अर्थः तस्यैव उच्यते। यत्र वाच्यार्थस्य विद्यमानत्वे अपरार्थस्य प्रतीतिर्भविष्यति तर्हि तत्र अर्थीमूला भविष्यति। यत्र शब्दस्य विद्यमानत्वे अर्थस्य प्रतीतिर्भवति, शब्दस्य व्यपगमे तस्य अर्थस्य प्रतीतिर्न भविष्यति तर्हि तत्र अभिधामूला व्यञ्जना भविष्यति। शब्दम् आश्रित्य शब्दम् आहत्य यस्य अर्थस्य प्रतीतिर्भविष्यति सा अभिधामूला व्यञ्जना इत्युच्यते, सा व्यञ्जना अभिधा इत्युच्यते। यत्र अर्थम् आश्रित्य व्यङ्ग्यार्थस्य प्रतीतिर्भविष्यति, अर्थबोधिका यत्र व्यञ्जना भविष्यति तत्र अर्थी व्यञ्जना भविष्यति। उपकारकत्वम् उभयत्र शब्दस्य व्यञ्जकत्वे अर्थस्य व्यञ्जकत्वे शब्दस्य उपकारकत्वं तु तिष्ठत्येव। अतः उभावपि व्यञ्जकौ शब्दोऽपि व्यञ्जकः अर्थोऽपि व्यञ्जकः वर्तते। कुत्रचित् स्थले व्यङ्ग्यार्थोऽपि व्यञ्जको भवति, वाच्यार्थः व्यञ्जको भवति, लक्ष्यार्थः व्यञ्जको भवति, वाचकः शब्दोऽपि व्यञ्जको भवति। भवान् ध्वनि न आगच्छतु। पश्य निश्चल निस्पन्दा विसनिपत्रे राजते बलाका निर्मल। पश्य निश्चल निस्पन्दा विसनिपत्रे राजते बलाका निर्मल राजते बलाका निर्मल शंख सुक्तिरिव इत्याकारकं पद्यं वर्तते। तत्र व्यङ्ग्यार्थोऽपि व्यञ्जकः वर्तते। एवं क्रमेण वाच्यार्थोऽपि वाचकः शब्दोऽपि व्यञ्जको भवति, वाच्यार्थोऽपि व्यञ्जको भवति, लक्ष्यार्थोऽपि व्यञ्जको भवति, व्यञ्जकोऽपि व्यञ्जको भवति। एतावता अस्य महती परंपरा वर्तते व्यङ्ग्यार्थस्य। स च व्यङ्ग्यार्थः कदाचित् ध्वनिशब्देनापि विधीयते। यतो हि ध्वनन गमन प्रत्यायन व्यञ्जन इत्येते शब्दाः पर्यायवाचिनः सन्ति। ध्वनन गमन प्रत्यायन व्यञ्जन आदि शब्दाः सन्ति प्रत्ययभूताः। तत्र ध्वनि शब्दस्य बहवः अर्थाः कृताः विद्यन्ते। यतो हि शब्दोऽपि ध्वनिः वर्तते, अर्थोऽपि ध्वनिः वर्तते, व्यापारोऽपि ध्वनिः वर्तते, काव्यमपि ध्वनिः वर्तते। तर्हि पंचधा विभक्ताः वर्तन्ते ध्वनयः। यतो हि ध्वनतीति
ध्वनि यदा व्युत्पत्ति क्रियते कर्तरी प्रत्यय क्रियते ध्वनिति ध्वनि तर्हि शब्दोपि ध्वनि अर्थोपि ध्वनि इति आयाति। ध्वन्यते असौ ध्वनि कर्मणि यदा प्रत्यय क्रियते तर्हि ध्वन्यते असौ इति ध्वनि तर्हि व्यंग्यार्थोपि ध्वनि भवति। ध्वननम ध्वनि यदि एतादृशी व्युत्पत्ति क्रियते भावे प्रत्यय क्रियते तर्हि व्यापारः व्यंजना व्यापारोपि ध्वनि वर्तते। अथ च ध्वन्यते अस्मिन् इति ध्वनिः यदि अधिकरणे प्रत्यय क्रियते तर्हि काव्यमपि ध्वनि शब्देन उच्यते। तर्हि शब्दोपि ध्वनिः अर्थोपि ध्वनिः व्यंग्यार्थोपि ध्वनिः व्यंजना व्यापारोपि ध्वनि वर्तते काव्यमपि ध्वनि वर्तते। ध्वनि शब्दस्य व्यापकता सर्वत्र स्वीकृता वर्तते। एतावता एतादृशः यः ध्वनि वर्तते तस्य ध्वनेः स्वीकृतिः कुत्रापि भवेत् कुत्रापि न भवेत् तदर्थं वयं चिन्तिता न स्मः। परन्तु ध्वनि शब्दस्य यः खलु अवधारणा वर्तते ध्वनि शब्दस्य यः खलु भूमिका वर्तते तत्तु आनन्दवर्धनाचार्येण सम्यक् प्रतिपादितं। नैव केवलम् आनन्दवर्धनाचार्येण प्रतिपादितं तैः कथितं तैः उक्तं ध्वनि अस्ति इत्येतावता ध्वनि न वर्तते। यतोहि आदि काव्यतः वाल्मीकि आदि काव्यतः वैदिक कालतः एव ध्वनेः सद्भावः समवलोक्यते। वेदादिषु मंत्रेष्वपि वेदादिषु यत्र कुत्रापि बहवः मंत्राः एवं भूताः सन्ति आत्मानं रथिनं विद्धि मनः प्रग्रहमेव च। अत्र यः रूपकालङ्कारः वर्तते स कुतः समायातः रूपकालङ्कारः अस्य समुद्भावकः कः वर्तते वेदः एव वर्तते। यथैव वेदे अनेके पक्षाः प्रतिपादिताः सन्ति तथैव अलंकार शास्त्रस्य ये खलु पक्षाः सन्ति तेपि तत्रैव प्रतिपादिताः सन्ति। रसो वैसः रसं हि एवं लब्ध्वा आनन्दी भवति। तर्हि रस शब्दः अनिर्वचनीयः पदार्थः वर्तते। तर्हि अनिर्वचनीयस्य पदार्थस्य व्यञ्जनाय काचन अभिनवा वृत्ति स्वीकरणीया सा च वृत्ति अस्माकं मते व्यञ्जना वृत्ति वर्तते। अतएव आनन्दवर्धनाचार्येण उक्तं काव्यस्य आत्मा ध्वनिरिति बुधैर्यः समामनात् पूर्वः तस्याभावं जगदुरपरे भात्तमाहुस्तदन्ये केचित् वाचां स्थितमविषये तत्त्वमुचुस्तदीयं तेन ब्रूमः सहृदय मनः प्रीतये तत्स्वरूपम्। सहृदय मनः प्रीतये तत्स्वरूपं ध्वने स्वरूपं सहृदयानां मनांसि यथा रञ्जयेयुः सहृदयानां मनांसि यथा प्रसन्नताम् उपेयुः तदर्थम अस्माभिः ध्वनि स्थापना कृता। ध्वनि स्थापना सामान्य जनानां कृते नास्ति। ध्वनि पदार्थः एतादृशः वर्तते ये खलु सहृदया भविष्यन्ति विविध शास्त्र मर्मज्ञा भविष्यन्ति तेषां हृदि एव ध्वनि पदार्थः प्रकाशते तेषां हृदि एव ध्वनि स्वरूपं रोचते। अतः ध्वनि पदार्थस्य अवधारणा समेषां कृते नास्ति। समे ये खलु विद्वांसः सन्ति विभिन्नेषु शास्त्रेषु प्रविष्टाः सन्ति तेषां कृते ध्वनि पदार्थः अस्माभिः निरूप्यते। यदुक्तम् आनन्दवर्धनाचार्येण येषां काव्यानुशीलनाभ्यास वसाद् विषदीभूते मनोमुकुरे भवति वर्णनीय तन्मयी भवन योग्यता ते भवन्ति स्वहृदय संवाद भाग सहृदयाः। सहृदयाः सर्वे न भवितुम् अर्हन्ति यतोहि सहृदयानां काचन वर्तते निकष ग्रावा वर्तते कश्चन यत्र सहृदयाः विभिन्नेषु काव्येषु प्रविष्टा भवन्ति ये अनेक विधानां काव्यानाम् अनुशीलनं कुर्वन्ति समेषां शास्त्राणाम् आलोडनं कुर्वन्ति तत्तत् शास्त्रेषु पारदृश्वाना भवन्ति तत्तत् शास्त्रेषु नदिष्णा भवन्ति। नदिष्णभूतानां पारदृश्वानां शास्त्रकाराणां हृदि ध्वनि स्थापना कथं स्यात् तदर्थं मदीयः अयं प्रयासः वर्तते। एतदर्थं ये खलु अभाववादिनः सन्ति ये ध्वनेः स्वरूपं नैव स्वीकुर्वन्ति तेषां कृते अस्य ध्वनेः पक्षः मया नैव स्थाप्यते। सहृदयानां कृते ध्वनेः स्वरूपं मया उच्यते कथ्यते भण्यते। यतोहि ध्वनि नामकः कश्चन पदार्थः सर्वजन संवेद्यः नास्ति सहृदयजन संवेद्यः वर्तते। अतएव उक्तं काव्यस्य आत्मा ध्वनिरिति बुधैर्यः समामनात् पूर्वः तस्य अभावं जगदुरपरे भाक्तमाहुस्तमन्ये
भाक्तमाहुस्तमन्ये केचिद् वाचां स्थितम विषये तत्त्वमूर्चुस्तदीयं तेन ब्रूमः सहृदय मनः प्रीते तत्स्वरूपम्। अथ च सरस्वती स्वादि तदर्थ वस्तु निस्यन्दमाना महतां कवीनाम् अलोक सामान्यम् अभिव्यनक्ति परिस्फुरन्तं प्रतिभा विशेषम्। तो ही अपूर्व वस्तु निर्माण क्षमा प्रज्ञैव प्रतिभा इत्युच्यते। समेषां हृदि प्रतिभा तो प्रतिभावन्तः सर्वे भवन्ति। यह जगति नास्ति कोऽपि एतादृशः जनः येषां हृदि प्रतिभा नास्ति। तादृशी प्रतिभा अपेक्षिता भवति, तादृशी मेधाशक्ति आवश्यकता भवति, या शक्ति समेषां हृदि न भवति। धारणावतिर्मेधा धारणावती बुद्धिरेव मेधा इत्युच्यते। तथैव प्रतिभा सामान्य प्रतिभा तो समेषां जनानां हृदि तिष्ठति, किंतु या प्रतिभा अपूर्व वस्तु निर्माण क्षमा प्रज्ञा सा प्रज्ञा सा का प्रतिभा इत्युच्यते सा समेषां हृदि नैव तिष्ठति। बिरला एव भवन्ति इह जगति इह विश्वस्मिन् केचन विलक्षणा एव जनाः भवन्ति, विद्वांसः भवन्ति, येषां हृदि एतादृशानां प्रतिभानां समुदयः संजायते। अतएव उक्तं कि परिस्फुरन्तं प्रतिभा विशेषम् अपूर्व वस्तु निर्माण क्षमा प्रज्ञा येषां हृदि वर्तते तेषां कृते व्यङ्ग्यार्थः वर्तते, तेषां कृते ध्वनिः वर्तते, तएव जनाः व्यङ्ग्यार्थं ज्ञास्यन्ति, तएव जनाः ध्वनि पदार्थं ज्ञास्यन्ति। अन्यथा समेषां कृते व्यङ्ग्यार्थस्य ध्वनि पदार्थस्य उपस्थापनं तु सिक्ताभ्यः तैलमिव प्रतीयते। यतो हि ये काव्यज्ञा नैव सन्ति, ये खलु काव्यं न जानन्ति, काव्यं नानुशीलयन्ति, तेषां कृते ध्वनि पदार्थस्य का चर्चा। अतएव उक्तं काव्यस्य आत्मा स एव अर्थः तथा चादि कवे पुरा क्रौञ्चद्वन्द्व वियोगोत्थः शोकश्लोकत्वमागतः। कदाचित् शोकः एव श्लोकमागतः। आदिकवेः वाल्मीकेः रामायणं स्मरामः, सर्वे विद्वांसः इदानीं जानन्ति यत् शोकश्लोकत्वमागतः। तत्र शोकः एव श्लोकः करुणरसस्य स्थायी भावः शोकः वर्तते। इष्टनाशादभिश्चेतो वैक्लव्यं शोक शब्दभाक्। तर्हि शोकः संजातः, स च शोकः कः क्रौञ्चद्वन्द्व वियोगोत्थः शोकः। शोकः एव साधारणीकृत व्यापारेण तावत् रसतया परिणतः संजातः, न तु मुनेः शोकः मुनेः शोकः रसतया नहीं परिणतः संजातः। यतो मुनेः शोको न भवति, मुनेः हृदय कश्चन शोको न जायते। बहवः विद्वांसः इत्थं व्याख्यानं कुर्वन्ति मुनेः शोकः करुणरसतया परिणतः संजातः। इत्थं नैव चिन्तनीयं। मुनेः हृदि शोकः न संजायते, शोकः क्रौञ्चद्वन्द्व वियोगोत्थः शोकः क्रौञ्चो शोकः आसीत्, सा शोकः साधारणीकरण व्यापारेण मुने हृदि आयातः, अतः करुणरसतया परिणतः संजातः। यदुक्तं साहित्य दर्पणे व्यापारो सिद्धिभावादेव नाम्ना साधारणीकृतं यत्प्रभावेन व्यत्यासं साथोऽधिकलवनादय प्रमाता पदभेदेन आत्मानं। कृपया म्यूटं करोतु। यतो हि साहित्य शास्त्रे कश्चन व्यापारः वर्तते साधारणीकरण व्यापारः। तेन व्यापारेण तस्मात् व्यापार बलात् मुनेः अपि मुनेः शोकः नासीत्, करुञ्च द्वन्द्व वियोगोत्थः शोकः मुनेः हृदि आगत्य साधारणीकरण व्यापारेण सः शोकः श्लोक करुणरसतया परिणतः संजातः। यतो हि शोकः एव अस्थायीतया पृथक पृथक रसादीनां पृथक पृथक अस्थायी भावो भवति। स च अस्थायी भावः अनादिकालतः सहृदयानां हृदि वासनात्मकतया तिष्ठति। अतः सैव अस्थायी भावः कदाचित् रसरूपेण परिणतो भवति। समेषु सर्वत्र रसेषु इयमेव प्रक्रिया वर्तते। शृङ्गाररसस्य यथा रति अस्थायी भावः वर्तते, करुणरसस्य यथा शोकः वर्तते, तथैव अन्येषामपि रसानां पृथक पृथक अस्थायी भावाः वर्तन्ते। ते अस्थायी भावाः एव रसरूपतया परिणताः भवन्ति। अतः मुनेः यः खलु शोकः सैव रसतया नैव परिणतः संजातः। यतो हि साधारणीकरण व्यापारस्य स्थापना अलंकार शास्त्रे सर्वप्रथमं तावत् भट्टनायकेनैव कृतं। भट्टनायकात् पूर्वं साधारणीकरण व्यापारस्य कल्पनैव नासीत्। भट्टनायकेनैव भावकत्व व्यापारः भोजकत्व व्यापारः स्वीकृतः। भावकत्व व्यापारः वर्तते साधारणीकरण व्यापारः, भोजकत्व व्यापारः वर्तते व्यंजना व्यापारः,
अतः साधारणीकरण व्यापार महिम्ना ये खलु रामादयः सीतादयः द्वापर युगिनाः आसन् ते सर्वे साधारणीकरण व्यापार माध्यमेन अद्यतनीयाः रंगमंचे प्रतीयन्ते। तत्र साधारणीकरण व्यापारस्य महिमा वर्तते। यतो हि साधारणीकरण व्यापारः यदि न स्यात् तर्हि परस्य न परस्येति ममेति न ममेति च तदा स्वादे विभावादे परिच्छेदो न वर्तते। तर्हि द्वापर त्रेतायुगिना या सीता आसीत् रामस्य आसीत् अद्यतनीया या यः रामः वर्तते अद्यतनीया या सीता वर्तते तया सीतया तेन रामेण सह तस्या सीताया तस्य रामस्य कीदृशः सम्बन्धः स्यात्। अतः तत्र साधारणीकरण व्यापार माध्यमेन उभयत्र अभेदः स्वीक्रियते। रसप्रतीति काले अयं परः अयम् अपरः अयम् इयं मदीया नास्ति अहम अहम तदीया नास्मि अयम् अन्यः वर्तते इयम् अन्या वर्तते एतादृशी प्रतीतिर्नैव भवति। तत्र अभेदेनैव सर्वत्र समेषां हृदि सहृदयानां हृदि अभेदेन प्रतीतिर्जायते। अतः अभेदबोधकः कश्चन व्यापारः वर्तते साधारणीकरण व्यापारः यस्य व्यापारस्य माध्यमेन व्यङ्ग्यार्थस्य प्रतीतिर्भवति। अतः अभेदबोधकः व्यापारः साधारणीकरण व्यापारः वर्तते। व्यञ्जना व्यङ्ग्यार्थस्य बोधिका या व्यञ्जना शक्ति वर्तते तस्यां शक्तौ सहायिका वर्तते। अतः सापि शक्ति सोपि व्यापारः अस्माभिः स्वीकरणीयः। इत्थं च पश्यामः यत् सर्वत्र व्यञ्जनाया वर्तते प्रभावः। नैयायिकानां मतेपि मीमांसकानां मतेपि वैयाकरणानां मते वैयाकरणाः स्वीकुर्वन्ति। वैयाकरणानां तु चातुर्यं पाण्डित्यं पृथक् एव वर्तते। वैयाकरणाः अभिधां स्वीकुर्वन्ति वैयाकरणाः कर्तन्ति परन्तु वर्तते विधां परन्तु नागेशेन व्यञ्जनायाः कथम् लक्षणां तां स्वीकुर्वन्ति। अतः कीदृशः भवतां पक्षः कीदृशः भवतां संरम्भः स्वीकुर्वन्ति। पुत्रं भवन्तः न जानन्ति। पुत्र विषये भवताम् अवधारणा वर्तते पुत्रः नास्ति पौत्रं वर्तते। पुत्रं विहाय पौत्रं कथं भविष्यति। व्याकरणानां एव तन्मतेपि व्यञ्जना वर्तते। शास्त्रकाराणां ये पक्षाः सन्ति तत्र सर्वत्र व्यञ्जना व्यञ्जनावृत्ति विरमामि भवदर्थम् अवसरो दत्तः तदर्थं सर्वे धन्यवादाः। नास्मि तादृशी स्थितिः नासीत् परन्तु विदुषाम् आदेशः मार्गः एव भवति। भवन्तः सर्वे विद्वांसः सन्ति। यदि सञ्जातं काचन त्रुटिः सञ्जाता तत्तु सर्वाः क्षन्तव्याः। भवतां कृते धन्यवादाः। एवमेव अयं कार्यक्रमः प्रचलेत् अग्रेपि इत्थमेव कार्यक्रमः भवन्तः अग्रे सारयन्तु। जनाः विशेषतः कार्यक्रमः लाभप्रदो भविष्यति। सर्वेषां कृते धन्यवादः। आरम्भः भवतु। सर्वमङ्गलमस्तु।
गौरी नारायण श्रुतम् अस्माभिः अस्माकं गुरुवर्याणां संस्कृत विश्वविद्यालयस्य पूर्वकुलपतीनां विशेष विविध विद्या विद्योतिकान्तःकरणानां तत्र भवतां मातृभाषावर संस्कृतभाषिणां विशिष्टं व्याख्यानं तत्र एकं पद्यं वर्तते कस्यचित् कवेः साहित्यपाठो निधिमन्थनोत्थं काव्यामृतं रक्षते कवीन्द्रा इति। तस्य तात्पर्यम् अस्ति यत् संस्कृत वाङ्मय रूप समुद्रस्य मन्थनात् काव्यरूपम् अमृतं निःसृतम्। एतस्य तात्पर्यं वर्तते संस्कृत वाङ्मये ये यानिकानि शास्त्राणि वर्तन्ते वेदा भवन्तु उपनिषदः पुराणानि वाद्यानिकानि पुस्तकानि ये के वा ग्रन्थाः वर्तन्ते तेषां सर्वेषां ग्रन्थानां यत् वर्तते सारतत्त्वं तदेव काव्यं वर्तते। एतस्य आशयः वर्तते यत् साहित्यशास्त्रस्य किं वा काव्यशास्त्रस्य ज्ञानाय सर्वेषां शास्त्राणां ज्ञानम् आवश्यकम् इति वर्तते तस्य आशयः तस्य पद्यस्य। अधुना गुरुवर्याणां व्याख्यानं यत् श्रुतम् अस्माभिः तस्मादपि ज्ञातं यत् साहित्यस्य ज्ञानाय संस्कृत वाङ्मये यानि कानि शास्त्राणि सन्ति तेषां सर्वेषां शास्त्राणां ज्ञानम् आवश्यकं। यावत् ज्ञानम् अन्येषां शास्त्राणां भविष्यति तावत् साहित्यस्य ज्ञानं भविष्यति इति निश्चितं। तत्र व्यञ्जनाविषये महाशयाः उक्तवन्तः यत् किं कथयति ततीयमानं पुनरन्यदेव वस्तुस्ति वाणीषु महाकवीनां यत्तत् प्रसिद्धावयवातिरिक्तं विभाति लावण्य विवाङ्गनासु ध्वन्यालोककारः आनन्दवर्धनाचार्यः ध्वन्यालोके कथयति काव्यस्यात्मा ध्वनिति बुधे जः समामनात् पूर्वः तस्याभावं जगदुरपरे भासमाहुः समन्ये केचित् वाचामविषये तत्त्वमूचुस्तदीयं तेन ब्रूमः सहृदय मनः पीतये तत्स्वरूपमिति। काव्यस्यात्मा ध्वनिः इति यदुक्तं ध्वनिकारेण तत्र ध्वनिः कः तो व्यङ्ग्यार्थः एव ध्वनिः। तत्र व्यङ्ग्यार्थः त्रिविधः भवति वस्तुरूपव्यङ्ग्यः अलङ्काररूपव्यङ्ग्यः किं कथ्यते रसरूपव्यङ्ग्यः। तत्र तु लिखितम् अस्ति काव्यप्रकाशकारेण काव्यप्रकाशेऽपि कथयति काव्यस्य उत्तम मध्यम अधम इति भेदत्रयं करोति काव्यप्रकाशकारः। तत्रापि इदम् उत्तम अतिशयने व्यङ्ग्ये वाच्यात् ध्वनिर्बुधैः कथितः इति कथयति यत्र वाच्यार्थात् व्यङ्ग्यार्थस्य अधिकं वर्तते वैशिष्ट्यं तत् उत्तमं काव्यं भवति यत्र मध्यमं भवति व्यङ्ग्यार्थस्य वैशिष्ट्यं तत्र मध्यमं काव्यं भवति इति। तत्र कथनस्य आशयः वर्तते यः व्यङ्ग्यार्थः यः वर्तते स एव वर्तते साहित्यशास्त्रस्य आत्मा। तस्य व्यङ्ग्यार्थस्य स्वीकारं मीमांसकाः अपि कुर्वन्ति नैयायिकाः अपि कुर्वन्ति वैयाकरणाः लक्षणां स्वीकुर्वन्ति परञ्च व्यञ्जनां न स्वीकुर्वन्ति इत्यादि विविधशास्त्राणां शास्त्रज्ञानां मतम् उपस्थापितं महाशयैः गुरुवर्यैः। तत्र काव्यप्रकाशेऽपि वर्तते एव किं कथ्यते अभिधा लक्षणा व्यञ्जना तिस्रा शब्दस्य सतयः शब्दोऽपि त्रिविधः वाक्यः लाक्षणिकः व्यञ्जकश्च अर्थोऽपि त्रिविधः वाक्यः लक्ष्यः व्यङ्ग्यश्च। तत्र मीमांसकानां मतं यत् वर्तते अभितान्वयवादीनां मतम् अन्विताभिधानवादिनः मतम् अभितान्वयवादीनां मतं तात्पर्यार्थेष्वपि केषुचित् तात्पर्यार्थ्यावृत्तिः अपि वर्तते तुरीया वृत्तिः मीमांसकानां मते। तस्य मीमांसकस्य अपि पक्षद्वयं वर्तते एकस्य पक्षस्य मतमस्ति अन्विताभिधानवादी मतेन तु किं कथयति तत्र तात्पर्याख्यावृत्त्याः आवश्यकता एव न भविष्यति इत्यादि विशिष्ट किं कथयति बहून् पक्षान् उपस्थाप्य तेषां पक्षाणां समाधानं कृतवन्तः। तत् श्रुतम् अस्माभिः एतादृशं विशिष्टव्याख्यानं सदा सर्वदा भवेत्। तदा तु न केवलं छात्राणाम् उपकारः भवेत् परन्तु किं कथयति अस्माकं शिक्षकाणाम् अपि उपकारः भविष्यति इति अहं मन्ये। एतादृशः एव कार्यक्रमः भवेत् अग्रेपि भवेत् प्रति शनिवासरं भवेत् इति एतदर्थम् अस्माकं प्राचार्याः निवेद्यन्ते यत् एतादृशानां विशिष्टानां विदुषां व्याख्यानं भवेत् प्रति शनिवासरं
येन व्याख्यानेन न केवलं छात्राः लाभान्विताः भविष्यन्ति अपितु वयम् अध्यापकाः शिक्षकाः अन्ये ये किं कथ्यते शोधकाः गवेषकाः छात्राः वर्तन्ते। अत्र वयं पश्यामः यत् केवल नारायण महाशयाः प्रधानाचार्याः ये खलु सेवानिवृत्ताः ते अपि सन्ति अस्मिन् कार्यक्रमे, ते अपि शृण्वन्ति। तादृशाः संस्कृतानुरागिणः तेषां सर्वेषां लाभः भवेत्। अतः एतादृशः कार्यक्रमः प्रति शनिवासरं भवेत्। एतदर्थं निवेदनं करोमि प्राचार्य महोदयान्। अतः परं प्रश्नोत्तरकालः वर्तते। अत्र यत् व्याख्यानं जातं तस्य व्याख्यानस्य सम्बद्धाः प्रश्नाः यदि केषाञ्चित् सहभागिनां यदि भवेत् तर्हि ते प्रश्नं कर्तुं शक्नुवन्ति। सन्ति केचन सहभागिनः कोऽपि य खलु व्याख्यान सम्बद्धं प्रश्नं कर्तुम् इच्छति। अत्र काचन जिज्ञासा भवेत्, कश्चन प्रश्नः भवेत् व्यञ्जनाविषये, तर्हि प्रश्नं कर्तुं शक्यते। यदि कोऽपि श्रोता कमपि प्रश्नं कर्तुम् इच्छति चेत् प्रश्नं करोतु। व्यञ्जनाविषये, साहित्यविषये अत्र ये सन्ति विशेषज्ञाः ते उत्तरं दास्यन्ति। करोतु प्रश्नं। हरि ओम्। नमामि गुरुजी। वदतु। नमामि गुरुजी। किमस्ति नैयायिकनये शक्तिलक्षणा इति भेदात् प्रत्यये द्वैविध्यमस्ति। तत्र लक्षणापि द्विधा अस्ति, रूढिमूला प्रयोजनमूला इति भेदात्। ताभ्याम् एव लक्षणाभ्यां तत्र यथेष्टार्थलाभः स्यात्। पुनः व्यञ्जनावृत्तेः अंगीकरणं कथं, यथा नैयायिकैः नाङ्गीक्रियते व्यञ्जनावृत्तेः तथैव साहित्यिकैः अपि कथं न तथा स्वीक्रियते इति मदीयः प्रश्नः। तत्र यद्यपि प्रश्नस्य उत्तरं तु दास्यति विशेषज्ञः, परञ्च ज्ञायते यत् गुरुवर्गः नास्ति उपस्थितः यथा अनुभूयते। तत्र किं कथयति, रूढिवादी लक्षणा या भवति प्रयोजनवती लक्षणा या भवति। तत्र प्रयोजनवती लक्षणा या वर्तते तस्य प्रयोजनस्य माने लक्षणकरणस्य प्रयोजनं यत् वर्तते तस्य प्रयोजनस्य ज्ञानं लक्षणया न भवति। तदर्थं व्यञ्जनावृत्तिः स्वीक्रियते साहित्यिकैः। यथा गंगायां घोषः इति यत् वर्तते तत्र गंगायां घोषः इति कथनस्य आशयः वर्तते यत् किं गंगायां तु घोषः सम्भवः नास्ति, तर्हि गंगातटे घोषः इति कथनस्य आशयः वर्तते। तदर्थं गंगातटे घोषः यदि प्रयोगः क्रियते तर्हि किं भवति कि गंगातः बहु दूरं यावत् गंगातटम् उच्यते। यथा परञ्च गंगायां घोषः इति कथनस्य आशयः यत् वर्तते कि गंगायाः यत् शैत्यपावनत्व वर्तते, शैत्यपावनत्वरूपार्थः ज्ञायते जया शक्त्या सा व्यञ्जना इति साहित्यिकानां वर्तते मतं। तत्र प्रयोजनं यत् वर्तते, प्रयोजनवती लक्षणाकरणस्य प्रयोजनं यत् वर्तते, उद्देश्यं यत् वर्तते, तस्य उद्देश्यज्ञानं किं कथयति भवति व्यञ्जनया इति वर्तते तस्य कथनस्य आशयः। गुरुजी, तत्र प्रयोजनमूला व्यञ्जना लक्षणया एव तथा तथेष्टार्थलाभः स्यात्। यतोहि तत्र तस्य उद्देश्यमेव अस्ति गङ्गायाः घोषः इत्यत्र शीतत्वपावनत्वप्रतीतिः इति। तत्र किं भवति यत् कथयति यत् एका शक्ति या भवति सः एकम् अर्थं ज्ञापयित्वा विरमिता भवति एक कापि शक्ति। तर्हि लक्षणा शक्ति यत्र आगच्छति तत्तु समीपार्थकः यः अर्थः वर्तते, समीपरूपार्थः तम् अर्थं बोधयित्वा लक्षणा शक्ति
निर्मिता भवति। तदनन्तरं शैत्यपावनत्व रूपः यः अर्थः वर्तते तम् अर्थं बोधयितुं व्यञ्जनाशक्तेः आवश्यकता भवति इति वर्तते तात्पर्यम्। यतोहि एका शक्तिः निर्मिता भवति इति वर्तते तस्य किं कथ्यते नया नीति साहित्यशास्त्रस्य। आम्, शब्द बुद्धि कर्मणां विरम्य व्यापार अभावः इति न्यायः अपि स्मर्यते। तदेव तत्र व्यञ्जनायाः आवश्यकता जाता। भवतु अन्यः कोऽपि? साहित्य पाठोनिधिमन्थनोत्थम इत्यस्य आशयः ज्ञातः न वा? यावत् पर्यन्तं साहित्यस्य ज्ञानं न भविष्यति तावत् पर्यन्तं वैदुष्यं न आगमिष्यति। अतएव सर्वाणि शास्त्राणि अधीत्य पठित्वा साहित्यस्य अध्ययनं सम्यक्तया करणीयं। तदेव वैदुष्यम् आगमिष्यति। यतोहि साहित्यं यत् वर्तते तत् साहित्यपाठोनिधिमन्थनोत्थम काव्यामृतं वर्तते। साहित्यपाठोनिधि इत्यस्य आशयः वर्तते यत् संपूर्ण संस्कृत वाङ्मय ग्रंथ रूप समुद्रस्य मंथनात् यत् सारम् अमृतं निःसृतं तदेव काव्यं वर्तते। एतावता ज्ञायते यत् सर्वेषां शास्त्राणां ज्ञानानन्तरं साहित्यस्य अध्ययनं करणीयं। तदा किं भवति? सर्वाङ्गीनं ज्ञानम् आगच्छति। अथवा एतद् वदतु यत् साहित्यस्य सम्यक्तया अध्ययनं कृत्वा एव वैदुष्यम् आगमिष्यति, सर्वेषां शास्त्राणां ज्ञानं भविष्यति इति। अतः साहित्यं सम्यक्तया अध्येतव्यम् इत्यपि आशयः वर्तते। तत्र बहूनां शास्त्राणाम् आगच्छति तथ्यं तस्य भवति समाधानं। भवतु अन्यः कोऽपि? अन्यः कोऽपि भवति चेत् अस्ति चेत् वदतु, प्रश्नं करोतु। नास्ति नास्ति चेत् समयः तु समागतः। ज्ञायते यत् अध्यक्ष महोदयाः व्यस्ताः सन्ति इति जानामि। यत् तत्र आसीत् मीटिंग मध्ये अस्ति। तर्हि अध्यक्षीय भाषणम् अस्माकं महाविद्यालयस्य प्राचार्याः वाचस्पति विभूषिताः अस्माकं गुरुवर्गाः व्याकरण शास्त्रमर्मज्ञाः प्राचार्य महोदयाः डॉक्टर सदानंद झा महाशयाः एव अध्यक्षीय भाषणं करिष्यन्ति। तर्हि अध्यक्षीय भाषणाय निवेद्यन्ते अस्माकं महाविद्यालयस्य प्राचार्याः अस्माकं गुरुवर्गाः डॉक्टर सदानंद झा महाशयाः आगच्छन्तु अध्यक्षीय उद्बोधनं कुर्वन्तु इति। हार घनसार सुधाकराभां कल्याणदां कनकचंपकदाम भूषाम् उत्तुंग पीन कुचकुंभ मनोहरांगीं वाणीं नमामि मनसा वचसा विमुक्त्यै। मान्याः कुलपतयः, सम्मान्याः अस्मत् महाविद्यालयस्य पंडित कृष्णमोहन दास ब्रह्मचारी महाभागा संस्थापक सदस्या, अत्र डॉक्टर रमेश कुमार झा महोदया, डॉक्टर राघव झा महोदया, डॉक्टर कृष्णमोहन झा महाशया, कृष्ण कुमार मिश्र, डॉक्टर सुशील कुमार, डॉक्टर संगीत कुमार, डॉक्टर सोनी कुमारी, डॉक्टर मीनाक्षी जोशी, छात्रा प्रतिभाशालिनः छात्राश्च। महाविद्यालये प्रतिवासरे शास्त्रावगाहिनी व्याख्यानमाला अस्माभिः समायोज्यते। अस्यां शास्त्रावगाहिन्यां विशिष्ट विदुषां व्याख्यानं भवति। यतोहि महाविद्यालयस्थानां छात्राणां शास्त्रज्ञानाय विदुषां मनोविनोदाय स्वान्त सुखाय अस्माभिः रायोज्यते। एतत् परंपरायाम् अद्य
चतुरस्र वैदुष्य मंडितानां कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालय कुलपति चराणां प्रोफेसर देवनारायण झा महाभागानां व्यंजना विषय अवलंब्य विशिष्ट व्याख्यानं श्रावं श्रावं मो मुद्यते मे मन परम सौभाग्यवशादेव एभिः पंडित तल्लदैः पूर्वमेव कृपानुमति प्रदत्तास्ति व्याख्यानाय एतदर्थं पंडित प्रकांडान् सादरं वन्दामहे। महाविद्यालय पक्षतः अंतर्जालीय जाह्नवी संस्कृत त्रैमासिक पत्रिका पक्षतः एतेषां महाविदुषां दर्शनमपि पुण्यप्रदमेव यदि एता पंडितानां विशिष्टं व्याख्यानं भवेत् प्रति शनिवासरे तदा अवश्यमेव महाविद्यालयस्था छात्रा शास्त्र प्रवीणा भविष्यन्ति। वयं वैयाकरणा यथा लक्षण विषये बद्ध परिकरा सन्तः खंडनं कुर्मः न तथा व्यंजना विषये प्राचीन शाब्दिका भट्टोज दीक्षित प्रभृतयः शक्ति लक्षणान्यतर रूप पदेन व्यंजनाया ग्रहणं भवति। अत्र परम लघु मंजूषायां नागेशा इत्थं प्रतिपादितवन्तः यत् मुख्यार्थवाद निरपेक्ष बोधजनको मुख्यार्थ संबंध साधारण प्रसिद्धार्थ विषय को वक्र्याद वैशिष्ट्य प्रतिभाद्युत बुद्ध संस्कार विशेषो व्यंजन तस्या किमपि चमत्कार संचुत्वम् आर्यदितं भवति इति तु परम लघु मंजूषायां वंशी टीकायां पंडित वंशीधर मिश्रेणोक्तम्। व्यंजनायाः चमत्कारित्वं ध्वनिकृताप्यवा स्वस्वमर्थं बोधयित्वा विरतासु तिसृषु वृत्तिस्वविधा लक्षण तात्पर्याख्यासु जया तदरिक्तो अर्थो बोध्यते सा वृत्तिर्व्यंजनेति वदन्ति स्म आलंकारिका। मुख्यार्थवादमन्तरेणैव लक्षणा नैव प्रवर्तते किंतु व्यंजनया तु शून्यं वास गृहं इत्यादौ मुख्यार्थवादं विनैव संभोग श्रृंगारादि रूपोर्थ विशेषो बोध्यत इति लक्षणयापेक्षया अमुख्या व्यंजनया विशेषः उपकृतं बहुतत्रिक उच्यते इत्यादौ मुख्यार्थवाद सापेक्षत्वेपि व्यंजनाया न क्षति। महावैयाकरण नागेशेन इत्थम अभिहितं दंडी रुद्रट मम्मट बागभट्ट बामन राजशेखर जगन्नाथादिभिरालंकारिक प्रवरैः काव्य कारणतया निर्दिष्टानां सर्वेषामेवात्र संस्कार विशेष रूप व्यंजनोद्बोधकत्वेन ग्रहणम् अभीष्टम्। वैयाकरण भूखण सारेण वैयाकरण भूखण कार्येण कौंडभट्टेन लक्षणाया खंडनं कंठ रवेण कृतं न तथा व्यंजनाया। कौंडभट्टः पदार्थ दीपिकाया गच्छ गच्छसि चेत् कांत पंथान सन्तु ते शिवा गतोस्तमर्कः इत्यादिषु व्यंजनाया प्रभूतं समर्थनं कृतवान्। अत्र जे केचन अंतर्जालीय माध्यमेन समुपस्थिताः विद्वांसः सर्वे प्रणम्या विद्यन्ते। अत्र विशेषेण अत्र मत्सुहृद्बलाः अत्र समागतः केवल नारायण चौधरी महाभागा जे महाविद्यालयस्य सर्वदैव समर्थकाः वर्तन्ते तान् प्रति धन्यवादं ज्ञापयामि। एवमेव अत्र विशेषतः आयोजकाय डॉक्टर राघव झा महोदयाय, डॉक्टर रमेश झा महोदयाय, डॉक्टर मीनाक्षी जोशी महाभागायै एवमेव अत्र जे केचन महाविद्यालये वर्तन्ते डॉक्टर रूपेश कुमार झा एवमेव जे केचन वर्तन्ते ते सर्वे मिलित्वा एव अत्र प्रति शनिवासरे व्याख्यानाय बद्ध परिकराः विद्यन्ते। एतेषां सहयोगेनैव यत् किमपि करोम्यकारखं वा तत्सर्वम् एतेषां विदुषां पंडितानां वस्तुतः कृपामूलकं विद्यते। न अहं तु केवलम् एक एव कर्ता वर्तते किन्तु अत्र मूल कारणं समवायि कारणम् एते महानुभावाः विद्यन्ते। समेभ्यः धन्यवादान् प्रददामि जेत्र सहयोगं कृतवन्तः। अन्ते पुनरेकवारम् अहं भूयो प्रीति प्रमुखवचनं स्वागतं व्याहरामि इति कथयित्वा विरमामि।
सर माइक को अनम्यूट कीजिए आपका, आपकी आवाज नहीं आ रही है। यद्यपि श्रुतं किं कथयति अध्यक्षीय भाषण पुरस्सरं धन्यवाद ज्ञापनम् अस्माकं प्राचार्याः कृतवन्तः, तथापि अन्ते अहमपि स्वपक्षतः महाविद्यालय पक्षतः धन्यवादम् अपि कुर्मः। तत्र किं कथयति अस्माकं ये गुरुवर्गाः सन्ति, विशिष्टवक्तारः ये आसन् अद्यतनीयायाः सभायाः, तेषां कृते बहु धन्यवादं दद्मः। यतोहि ते तु तादृशाः अधुना न सन्ति यत् खलु यत्र कुत्रापि गत्वा भाषणं व्याख्यानं वा दास्यन्ति। ते तु विशिष्टाः जाताः, समयः अपि न वर्तते। तस्मात् व्यस्ततमात् समयात् यत् किञ्चित् समयम् अस्मभ्यं दत्तं, तदर्थं तेषां कृते धन्यवादं दद्मः। स्वपक्षतः महाविद्यालय पक्षतः महाविद्यालय परिवार पक्षतः धन्यवादं दद्मः। अतः परम् अस्माकं किं कथयति महाविद्यालयस्य आदिकालतः शुभचिन्तकाः लगमाग्रामवासिनः प्राचार्याः सेवानिवृत्ताः केवल नारायण झा महाशयाः वर्तन्ते, ये खलु आदितः कार्यक्रमस्य आदितः अन्तपर्यन्तम् अत्र उपस्थितम् आसीत्। तेषां कृते धन्यवादं दद्मः। इतः परम् अस्माकं महाविद्यालयस्य किं कथयति पेरेंट्स बॉडी मेंबर किं हरे कृष्ण ब्रह्मचारी महाशयाः, येषां कृपया एव अस्माकं महाविद्यालयः अधुना शोभायमानः वर्तते। अत्र बहवो विकासाः सञ्जाताः। एते महानुभावाः यदारभ्य किं कथयति स्वकार्यभारं स्वीकृतवन्तः, तदारभ्य अस्माकं महाविद्यालयस्य किं कथयति चौतरफा इति यत् भवति सः विकासः भवति। अत्र तादृशः विकासः अस्माकं महाविद्यालयस्य अधुना यत् भवति दुर्गः माने चारदीवारी इत्यस्य निर्माणं यत् भवति तत्तु किं कथयति DDU दीनदयाल उपाध्याय यूनिवर्सिटी गोरखपुर वद् चारदीवारी दुर्ग निर्माणं भवति। महाविद्यालयस्य मन्दिरस्य विकासः तादृशः एव जातः। महाविद्यालयस्य परिसरः यः वर्तते तस्यापि विकासः तादृशः। छात्राः एव पश्यन्तु, अस्मिन् कार्यक्रमे अपि बहवो छात्राः उपविष्टाः सन्तः, समस्तं कार्यक्रमं दृष्टवन्तः श्रुतवन्तः, सर्वे उपस्थिताः एव सन्ति। एतादृशानां विशिष्टानां महात्मनां ब्रह्मचारिणां हरे कृष्ण दास महानुभावानां कृते बहुशः धन्यवादं दद्मः। यत् एते महानुभावाः अवश्यमेव अस्माकं महाविद्यालयस्य यत् जल्लक्ष्यं वर्तते तत्र स्थापयिष्यति इति अहं कामये मन्ये च। अथ च अन्ये ये यथा मीनाक्षी महाशया वर्तते, एषा अपि संस्कृतानुरागिणी वर्तते। किं कथयति अस्माकं महाविद्यालयस्य ये केचन कार्यक्रमाः भवन्ति तेषु कार्यक्रमेषु सहभागिता प्रदानेन महाविद्यालयस्य विकासाय सदा सर्वदा तत्परा बद्धपरिकरा च दृश्यते। एतदर्थं तस्यै अपि धन्यवादं दद्मः। अतः परम् अन्ये ये केचन अस्माकं महाविद्यालयीयाः प्राध्यापकाः कर्मचारिणः पूर्ववर्तिनः छात्राः ये खलु अधुना शिक्षकाः सञ्जाताः अस्ति। अस्य महाविद्यालयस्य सन्ति छात्राः, परञ्च साम्प्रतं ते शिक्षकाः सन्ति कुत्रापि उच्च किं कथयति हाई स्कूल मध्ये, केचन वर्तन्ते कॉलेज मध्ये। तादृशाः अपि छात्राः अत्र भागं गृहीतवन्तः सन्ति, उपस्थिताः सन्ति। तेषां कृते अपि धन्यवादं दद्मः। केचन पूर्ववर्तिनः छात्राः वर्तन्ते ये गवेषकाः सन्ति, वा किं कथ्यते शिक्षाशास्त्री आदि कृत्वा इदानीं नियुक्तेः प्रतीक्षां कुर्वन्तः वर्तन्ते। तेषां सर्वेषां कृते धन्यवादं दद्मः। अन्ते च अत्र कार्यक्रमे ये केचन भागं गृहीतवन्तः तेषां सर्वेषां कृते धन्यवादं दत्वा प्रणमामि विरमामि च। अन्ते च अस्माकं महाविद्यालयस्य अधुना मेरुदण्डवत् कार्यं कुर्वन्तः
रूपेश कुमार झा महाशयः वर्तन्ते ये खलु सम्यक्तया किं कथयति आश्रमस्थाः छात्राः कथं दिनचर्यां पालयन्ति, कथं तैः दिनचर्या पालनीया इति निर्देशपुरस्सरं दिनचर्यां पालयन्ति, अहर्निशं छात्राणां हिताय सन्नद्धा भवन्ति, तादृशाः रूपेश झा महाशयाः वर्तन्ते। ते रूपेश झा महाशयाः निवेद्यन्ते यत् अत्र आगत्य शान्ति मंत्रेण अस्य कार्यक्रमस्य समापनं कुर्वन्तु। हरिः ओम् माधो शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिरापः शान्तिरोषधयः शान्ति वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्ति सर्वगं शान्तिः शान्तिरेव शान्ति सामा शान्तिरेधि। ओम शान्ति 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 सुशान्तिर्भवतु। अगला